भैया हरे नमः श्री कृष्णाय नमः श्री ब्रह्मदेवताय नमः पशुगुश्चमज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्मा देवाय परमात्मने नमोस्तुते अखण्डहिरण्यगर्भाभ्यां नमः विजयवृन्दाभ्यां नमः अरुन्धतीवशिष्टाभ्यां नमः श्री सीतारामाभ्यां नमः तदुर्दक्षद्वारा श्री परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते श्रीमते पवित्रे परिचिते उत्तैर्यज्ञेषु वर्धते आपोवायतिकं सर्वं विश्वाभूतान्यापप्राणाभास्मिन् सन्निधिं कुरु सानण्डायान्तु कलशोदकेन पूजार्थमक्षदान् समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं योगस्यपदमोरसस्तस्य भाजयते हनः उषितेरव मातरः तस्मारङ्गमामभोजस्य क्षयाय जन्मतः शुद्धोदकस्नानं समर्पयामि स्नानादृशामृत्यपुष्टां करीषणीयम् ईश्वरेकं सर्वभूतानां कामेहोपक्वयस्त्रियं पुष्पिणीः धर्राष्ट्रपदरीः काण्डसमुद्रस्य गृहायिने अलङ्करणार्थं सर्वाभरणार्थम् अक्षतान् समर्पयामि पुष्पैः पुपं वनस्पतिर्भवेदिर्यमानागन्धैः आग्रेय सर्वदेवानां धूपोऽयं प्रयुज्यतां महागणाधिपतये नमः धूपमाघ्रापयामि प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धः ॐ नपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा मध्यमध्यपानेति एकधा ब्रह्मणमुपहरति एकथैवैजमानायुष्टेजो दधाति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ट ओम पूर्वोक्तये मंगल विशेषण विशिष्ट धेनामदित्रयवतु सप्तमे पतित भरेतं योगाक्षं विश्वरूपाय वै नमः अमृतं वै प्राणामृतं चन्नास्त्रद्रुवने संजतुष्पदे प्रसन्नाय नमः वं प्रसादाभिमुखे नमः वं प्रभाय नमः चंद्राय नमः वं चंद्रसहोदर्ये नमः वं चतुर्भुजाय नमः वं इंदिराय नमः इंदुशेतनाय नमः वं आह्लादजनन्ये नमः वं पुष्टे नमः शिवाय नमः शिवकर्ये नमः वं विमलाय नमः वं विश्वजनन्ये नमः वं पुष्टदेवतां सर्वेभ्यो देवताभ्यो नमः धूपमाघ्रापयामि घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो पूर्णं ददाति आनन्दकर्पूरनीराजनन्तरिषयामि नीराजनानन्तरं शुद्धाचमनीयम् देवस्य भक्ते नमः रुद्रस्य नमः देवानां आशिष्यशानां संक्रन्दनो निमिष एकवीरशतगुंसेना साकमिन्द्रः संक्रन्दनेन निमिषेण दुष्मना युत्कारेण दुष्यवनेन दृष्टना तदिन्द्रेण देवहिष्टामयोपवस्थानभूत्यादराधना महिणाय चक्यते यावस्यमतमोर्दस्य मादेदेहनः उषितेन मातरः तस्मारङ्गमामवाजस्य तदिन्द्रेण देवदत्सहत्वं यथोन्तेन वृष्टाः शङ्किभर्वशे सद्गुस्रष्टा सयुध इन्द्रो गणेन सगुं दृष्टजित्सामबाबाहुषध्योर्वधन्वा प्रतिहिता बृहस्पते परिधीयार्भेण प्रवृणायुधादयन्नस्माकमे रथानां गोत्रविदं गोविदं वज्रबाहुभिसद्वासहोजाजेत्रमिन्द्ररथमातिष्ठ गोविदू सागाः वादोदार्यो वीरश्चित्यो अस्माकं सेना अवतु प्रयुत्सु यज्ञः पुर एतु सोमः देवसेनानामपि भञ्जतीनां जयन्तीनां मरुतो यन्मग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतं शर्ध उग्रम् नाद्ये प्रतिष्ठत्य सदिवः अन्तरिक्षं
वसुमान् भवति चन्द्रमा वा अपवं वेद योपामायतनं वेद आयतनवान् भवति योऽग्ने आयतनवान् भवति य एवं वेद योपामायतनं वेद सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो महालक्ष्मी महाकाली महासरस्वती स्वरूपिणी व्यापार लक्ष्मी देवता देवताभ्यो नमः सुवर्ण दिव्य मंत्रपुष्पं समर्पयामि यानि कानि च पापानि परमेश्वरार्पणमस्तु अपासोजमिति मां मत्वा क्षमस्व परमेश्वरी सर्वापराधान् दत्त्वा सुष्ठुतयो गिरो मे शिवयम् ईशानदेवाय नमः समदेवाय नमः रुद्रादेवाय नमः उग्राय देवाय नमः भीमादेवाय नमः महादेवाय नमः ओम यो वैताहं ब्रह्मणो ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवेण हविषा तस्मै देवाधिब्रुवन् अयं च ब्रह्मणस्पतिः Thank you, sir. ఇంకనా రైస్ Okay, sir. Thank you. Thank you so much, sir. థర్డ్ మూవీ రామ్ చరణ్ గారి హీరోగా సుకుమార్ గారి డైరెక్షన్లో
దేవిశ్రీ ప్రసాద్ గారి మ్యూజిక్, రత్నవేల్ గారి ముఖ్యమైన ముహూర్తం జరిగింది. అంతా కథ చాలా బాగా వచ్చింది. హోపింగ్ ఫర్ బిగ్ హిట్. అంత బాగా. అండ్ దేవి గారితో థర్డ్ మూవీ. థ్యాంక్స్ సార్, హ్యాట్రిక్ చేస్తుంది. హీరోయిన్ సమంత, మిగతా వివరాలు త్వరలో తిరిగి వస్తుంది. రోలింగ్. హాయ్, ఫస్ట్ ఆఫ్ ఆల్ ఒక విషయంలో చాలా చాలా హ్యాపీగా ఉందండి. మైత్రి మూవీస్ వాళ్ళు థర్డ్ మూవీ అన్నారు. ఆ 3 మూవీస్కి నేనే మ్యూజిక్ చేయడం ఇంకా చాలా చాలా హ్యాపీ. సో థ్యాంక్ యూ సో మచ్ సార్, థ్యాంక్ యూ. అండ్ ఏంటంటే అది మోస్ట్ కంఫర్టబుల్ ప్రొడక్షన్ అండి. అండ్ సో ఫ్రెండ్లీ అండ్ ఇట్స్ సో లవ్లీ టు వర్క్ విత్ దెమ్. అసలు వర్క్ చేసినట్టే ఉంటుంది. సో ఇట్స్ ఆల్వేస్ ఎవ్రీ మూవీ విత్ దెమ్. అంటే శ్రీమంతులు కానీ, జనతా గ్యారేజ్ కానీ, ఇట్స్ బీన్ అ వెరీ బ్యూటిఫుల్ జర్నీ. సో ఈ మూవీ కూడా ఇంకా చాలా బ్యూటిఫుల్ జర్నీ అవుతుందని అనుకుంటున్నాం. అండ్ సుక్కు గారితో వర్క్ చేయడం అంటే ఇంకా ఇప్పుడు సూపర్ హ్యాపీ. అండ్ చరణ్తో amazing to work. So I'm really so happy to be in this team. Thank you so much. All the best.